करे जय वांछित दायनि सिद्धिवरे जय भगवती देवी नमो वरदे जय पाप विनाशिनी बहु फल दे जय सोमनि सो कपाल धरे प्रणमामि तुझे बिना राति हरे प्रणमामि तुझे बिना राति हरे। प्रार्थना कोटि नमस्कार समर्पयामि, नमस्करोमि। भूर्भुवः स्वः श्री खोडस्मात्रिका दिव्यै नमः। आदि सप्तघृतमातृका दिव्यै नमः। हस्ते गृहीत्वा जलम बोली अन्य पूज्या श्री खोडस्मात्रिका आदि सप्तघृतमातृका दिव्यै नमः। चढ़ा दिया। अरे झाली चलो बिछावा फटाफट। चलो ड्यूटी तो आज ही तो ए बाबा, ले ले एखान के घर में सुंदर रहा का। अरे लोरी। चल जाओ वास्तु मंडल के पास। लोरी लोरी। अवान भावान तदवारि प्रतिधन्नो दुष्णे सन्नो भवद्विपदे सन् चतुष्पदे भूर्भुवः स्वः श्री वास्तु मंडल देवताभ्यो नमः। करा दिया, हाथ में अच्छा दिया और वास्तु मंडल देवता पे छुड़वाई। ओम सिकने नमः, ओम पाजन्ये नमः, ओम जयंताय नमः, ओम कुलिशुद्ध्याय नमः, ओम सूर्याय नमः, ओम सत्याय नमः, ओम वृष्याय नमः, ओम आकाशाय नमः, ओम वायवे नमः, ओम वैष्णवे नमः, ओम विद्याथाय नमः, ओम ऋषिराजाय नमः, ओम यमाय नमः, ओम गंधर्वाय नमः, ओम भृगराजाय नमः, ओम ऋगाय नमः, ओम प्रतिगणेभ्यो नमः, ओम देवालिकाय नमः, ओम सुग्रीवाय नमः, ओम पुष्दंताय नमः, ओम वरुणाय नमः, ओम असुराय नमः, ओम शेषाय नमः, ओम पापाय नमः, ओम रोगाय नमः, ओम अहे नमः, ओम मुखाय नमः, ओम भरताय नमः, ओम सोमाय नमः, ओम सर्पेभ्यो नमः, ओम आदित्य नमः, ओम दित्यै नमः, ओम अदभ्यो नमः, ओम सवित्राय नमः, ओम जयाय नमः, ओम रुद्राय नमः, ओम अर्णय नमः, ओम सवित्रे नमः, ओम विश्वस्ते नमः, ओम विद्युत दीपाय नमः, ओम मित्राय नमः, ओम राजलक्ष्मणे नमः, ओम पृथ्वीधराय नमः, ओम आपातपक्षाय नमः, ओम ब्रह्मणे नमः, ओम वाचस्पते नमः, ओम तर्कय नमः, ओम विभ्राय नमः, ओम पूतनाय नमः, ओम पापरक्षायै नमः, ओम यशगंधाय नमः, ओम अर्णये नमः, ओम ऋज्वकाय नमः, ओम प्लिक्षाय नमः, ओम इंद्राय नमः, ओम अग्नये नमः, ओम यमाय नमः, ओम नैऋत्याय नमः, ओम वरुणाय नमः, ओम बाहवे नमः, ओम कुबेराय नमः, ओम ईशान्याय नमः, ओम ब्रह्मणे नमः, ओम अनंताय नमः। अच्छा छुड़वा दी, वेदी के स्पर्श करवाई। ओम मनोजो तेजुखतामाजस्य बृहस्पति समिमां तनोत्वरिष्ठं जदगं समिमां ददातु विश्वे देवा सह्यमाद्यन्ताम प्रतिष्ठः सुप्रतिष्ठे बदे भवेत्ताम। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो नमः। पाद्य पाद्य समर्पयामि, हस्तो अर्घं समर्पयामि, मुखे आचमनीयं समर्पयामि, सर्वांगे आस्नानीयं जलं समर्पयामि। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो नमः। पंचामृतम आस्नानि समर्पयामि। पंचामृतम आस्नान्ते सोदोदक जलम आसनम समर्पयामि। भूर्भुवः स्वः वास्तु मंगल देवताभ्यो नमः वस्त्रं समर्पयामि। ओम जुवा सुवासा परवीतयाग सहस्रयान भवति जायमान तन्दिराजतभ्य उन्नयन्ति स्वद्य मांसदेव जन्तः वस्त्रं समर्पयामि। वस्त्रन्ते आचमनीयं जलं समर्पयामि। भूर्भुवः स्वः वास्तु मंगल देवताभ्यो नमः जगोपवीतं समर्पयामि। ओम ब्रह्मा जज्ञान प्रथमा पुरादिसीमिता सुरेन वेन आवा सबुधमा उप आसावे सता जजोनि सदा चवि। ओम भूर्भुवः स्वः श्री वास्तु मंडल देवताभ्यो नमः जगोपवीतं समर्पयामि। जगोपवीतन्ते आचमनीय जलं समर्पयामि। चंदनं समर्पयामि। ओम त्वां गन्धर्वघनन्दामिन स्वादपति त्वामोखदे सोमो राजा विद्वान् समादमुच्यत चंदनं समर्पयामि। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो नमः अर्चनं समर्पयामि। ओम अर्चनामि ऐवा प्रियादो कदासो कदासो भानव विभ्रान वितयामति जोजांग बिंदे हरि अर्चनं समर्पयामि। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो नमः पुष्पं पुष्पमाला समर्पयामि। ओम मल्यादिनी सुगंधिनी मायादानी हे प्रभो माया हितानि पुष्पाणि पुष्पाणि प्रतिगृह्यतां पुष्पं पुष्पमालां समर्पयामि। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो नमः दुर्वापुरान् समर्पयामि। ओम कंदात् कंदात् परोहन्ति परुका परस्परि एवान दुर्वे प्रतनु सहसेन सतेन च दुर्वापुरान् समर्पयामि। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो नमः बिल्पत्राणि समर्पयामि। ओम नमो विष्णे जगन्ने च नमः भग्ने जगन्ने नमः सूत्राय सुग्न्याय नमो दुग्न्याय च नमो दिष्टमे बिल्पत्राणि समर्पयामि। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो नमः समीपत्राणि समर्पयामि। ओम यतो यतो समीहते ततो नो अभयं कुरु नः कुरु प्रजाभ्यो अभयं नः पशुभ्यं समीपदं गुलालं समर्पयामि। नाना परिमल द्रव्याणि समर्पयामि। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो नमः सिंदूरं वर्णं समर्पयामि। वेदी के सिंदूर से वेदी टिकवा दें। ओम सिंदूरम शोभनम रक्तम सौभाग्यम सुखवर्धनम शुभदम कामदम चैव सिंदूरम प्रतिगृह्यताम सिंदूरम वर्णं समर्पयामि। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो सुगंधि द्रव्याणि समर्पयामि। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो नमः धूपम अर्पयामि। पर दीपम दर्शयामि। दिया जला दिया योजना के और अगरबत्ती जला के दिखा दिया, दिया जला दिया ही। ओम धूपम अर्पयामि पर दीपम दर्शयामि। हस्तौ प्रक्षालनम नैवेद्यम नैवेद्यामि। ओम नाभ्या आसीदन्तरिक्षगं शेषाद्योः समवदत पद्यां भौमिदितः श्वेता तथा लोकान् अकल्पयन् नैवेद्यम समर्पयामि। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो नमः नैवेद्यन्ते आचमनीयं जलं समर्पयामि। मुखे सुधिताम्बो पुंगी फलं समर्पयामि। ओम जाहा फलिनीर्जा अबलाय पुष्पा या च पुष्पिनी बृहस्पति परसोस्थानो मुञ्चन्तगुं असा मुखे सुधिताम्बो पुंगी फलं समर्पयामि। भूर्भुवः स्वः वास्तु मंडल देवताभ्यो नमः कीर्त्या पूजा सात गुणार्थे द्रव्य दक्षिणां समर्पयामि। ओम हिरण्यगर्भः संवदतागे भूतजजात पतिरेकयासि सदधार पृथिवीं कस्मै देवाभि हविखाभिधिम् कीर्त्या पूजा सात गुणार्थे द्रव्य दक्षिणां समर्पयामि। वास्तु मंडल देवताभ्यो नमः फूल दिया प्रार्थना न तात।